पूरिकोरं करुणावतारं संसारसारं भुजे हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरव्यामि भवं भवानी सरितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि। पूरिकोरं करुणावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि। ओ कर्पूरगौरं करुणावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी
सरितं नमामि कर्पूरगौरं करुणावतारं संसारे सारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि कर्पूरगौरं करुणावतारं संसारे सारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि कर्पूरगौरं करुणावतारं संसारे सारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि कर्पूरगौरं करुणावतारं संसारे सारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि कर्पूरगौरं करुणावतारं संसारे सारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि कर्पूरगौरं करुणावतारं संसारे सारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि कर्पूरगौरं करुणावतारं संसारे सारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि कर्पूरगौरं करुणावतारं संसारे सारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि कर्पूरगौरं करुणावतारं संसारे सारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि कर्पूरगौरं करुणावतारं संसारे सारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि भवं भवानी सरितं नमामि कर्पूरगौरं करुणावतारं संसारे सारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि
भवं भवानी सरितं नमामि, भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि, भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि, भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि, सरितं नमामि। कर्पूरगौरं कर्णावतारं सारसारं भुजेन्द्रहारं वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि, भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि, भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि, भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि, भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि, भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि, भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि, भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि, भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि, भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि। कर्पूरगौरं कर्णावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सरितं नमामि।
कर्पूरगौरं कर्णावतार संसारे सारं भुजेन्द्रयार सदा वसन्तं हृदयरविन्दे भवं भवामि कर्पूरगौरं कर्णावतार संसारे सारं भुजेन्द्रयार सदा वसन्तं हृदयरविन्दे भवं भवामि तं नमामि कर्पूरगौरं कर्णावतार संसारे सारं भुजेन्द्रयार सदा वसन्तं हृदयरविन्दे भवं शर्तं नमामि कर्पूरगौरं कर्णावतार संसारे सारं भुजेन्द्रयार सदा वसन्तं हृदयरविन्दे भवं तं नमामि कर्पूरगौरं कर्णावतार संसारे सारं भुजेन्द्रयार सदा वसन्तं हृदयरविन्दे भवं शर्तं नमामि कर्पूरगौरं कर्णावतार संसारे सारं भुजेन्द्रयार सदा वसन्तं हृदयरविन्दे भवं तं नमामि कर्पूरगौरं कर्णावतार संसारे सारं भुजेन्द्रयार सदा